हरि ओम नमः शिवाय। अथ विष्णुसहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णु प्रभु विष्णवे। नमः समस्तभूतानां आदिभूताय भूपर्ते अनेक रूप रूपाय विष्णु प्रभु विष्णवे। वैशम्पायनवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वस्य युधिष्ठिरा शान्तनवं पुनरेवाभवास्त। युधिष्ठिरवाच किमेकं दैवतं लोके किं वाप्येकं प्रायणं सतवन्ताकं कमर्चन्ता प्राप्नुर्मानवा शुभं। को धर्मस्य धर्माणां भवता प्रमो मत किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्मवाच जगत्प्रभुं देवदेव अनन्तं पुरुषोत्तमं सत्वन्नां सहस्रेण पुरुषसस्सितः तमे आचार्य नित्यं भक्ता पुरुषमव्ययं दानं सत्वन्नमश्च यजमानस्तमेव च अनादिनिधनं विष्णुं लोकमहेश्वरं लोकदक्षं सत्वन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मगं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं। यस्मै सर्वधर्माणां धर्मो अधिकतमो मतः यद्भक्त्या पुण्डरीकांशं सत्वैरित्यनर सदा। परमं यो महतेज परमं यो महतप परमं यो महद्ब्रह्मा परमं या परायणं पवित्राणां पवित्रं यो मंगलानां च मंगलं देवतं देवतानां च भूतानां यो अव्यपिता। यथा सर्वाणि भूतानि भवत्यादियुगागमे यस्मिंश्च प्रलीयन्ति पुनरेव युगस्यै तस्य लोकप्रधानस्य जगन्नाथस्य भूपति विष्णुर्नाम सहस्रं मे शरणु पापयापहम्। यानि नामानि गौणानि विख्यातानि महात्म ऋषिविप्रीगीतानि तानि वक्ष्यामि भूतये। ओम विष्णुर्वष्टकारो भूतभव भवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागति अव्यय पुरुष साक्षी क्षेत्र गोअक्षर एव च योगो योग विदाम नेता प्रधान पुरुषेश्वर नारसिंह वपु श्रीमान केशव पुरुषोत्तम सर्व सर्व शिव सतानुभूतादिर्निर्ध्रिय अव्यय शंभो भावनो भट्टा प्रभु प्रभु ईश्वर शंभु शंभुरादित्य पुष्करासो महास्वन अनादि निधनो दाता विदाता दातोरुत्तम अप्रमेय केश पद्मनाभो अमर प्रभु विश्वकर्मा मनुष्टष्ट सत्विष्ट सत्विरोधर अग्रा शाश्वत कृष्णो लोहिताक्ष प्रतर्दन प्रभुतस्त्रिधामं पवित्र मंगलम परम इंसान प्रांत प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधव मधुसूदन ईश्वरो विक्रमी धर्मी मेधावी विक्रम कर्म अनुत्तम दुरादक्ष कृतज्ञ कृतिरात्मवान सुरेश शरणं शर्म विश्वरेता प्रजाभव अहं संवत्सरो व्याल प्रत्यय सदर्शन अजय सर्वेश्वर सिद्ध सिद्धि सर्वदादिरुच्यत वर्षाक्त्रिभ्यात्मा सर्वयोग विनिसर्त वसुर वसु मना सत्य समात्मा संमित समय अमोघ पुंडरीकांशो वर्षकर्मा वर्षा कर्ती रुद्रो बहु शिरा बहुर विश्व योनि शुचि स्वा अमृत शाश्वत स्थानुर्वरारोहो महातपा सर्वज्ञ सर्वविद भानुर विश्व सेनो जनार्दन वेदो वेद विदंगो वेदंगो विद्वित कवि लोकदक्ष सुरादक्षो धर्मादक्ष कृताकृत चतुरात्मा चतुर्बहुस चतुर्दष्ट चतुर्भुज भराजनिर्भोजनं भोक्ता सस विष्णु जगदादिजय अनघो विजय जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामन प्रांशुर्मोघस्तिरुचित अतीन्द्रिय संग्रह श्रृंगो दत्तात्मा नियमो यम वेदो वेद सदा योगी वीरः माधव मधु इतीन्द्रियो महामायो महोत्साहो महाबला महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युति अनिर्देश पुरुषरीमान मे आत्मा महादृक् महेश्वासो मयि भर्ता श्रीनिवास सतां गति अनिरुद्र सुरानंदो गोविंदो गोविदाम्पति मरीचिर्दम्नो हंस सुपर्णो भुजगोत्तम हिरण्यनाभ सुतपा पद्मनाभ प्रजापति अमृत सर्वद्रक्ष्य संदाता संधिमासित्र अजो धर्मसन शास्ता विश्वात्मा सुरारिहा गुरुन गुरु तमो धाम सत्य सत्य पराक्रम निमिषो निमिष सर्गवि वासस्पति रुद्रादधि अग्निर्ग्रामणि श्रीमान न्यायो नेता समीरन। सहस्त्रमूर्धा विषात्मा सहस्त्र से सहस्त्रपात अवर्तनो नित्यात्मा समवर्त संप्रमद्धन हैं समर्थ को वही नर नीलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वधृग विश्वभूग विभू सत्कर्ता सत्कर्ता साधु जैन नारायणो नर असंख्यो अप्रिमात्मा विष्ट शिष्ट कस्तुति सिद्धार्थ सिद्ध संकल्प सिद्धि सिद्धि साधन वर्षाई वर्ष भो विष्णुर वर्ष परवा वर्षोधर वर्धनो वर्धमानश्च विवेकता सुति सागर सुबुधो दुर्धरो आगमी महेंद्रो वसु दो वसु नेक रूपो भद्र रूप स्थिति व्यस्त प्रकाशन ओजस तेजो द्युतिधर प्रकाश आत्मना प्रतापन रुद्रा सप्ता श्रोमंत्र चांद्रम सुरभास्कर युति अमृतम शुद्ध भव भानु सस बिंदु सुरेश ओस धर्म जगत सेतु सत्य धर्म पराक्रम भूत भव भवनाथ पवना पावनो नल काम हा काम कट कांत काम काम प्रदा प्रभु युगादि कट युगावृत्तो नेक मायो मास न अदर्श अव्यक्त रूपस्य शत्रुजित अनंत जित इष्टो इष्ट शिष्ट शिखंडिनो सो वृष क्रोधा क्रोध कर्कट्टा विष बाहुर महिद्र अच्युत पठित प्राण प्राण दवस बानुज पावनिधिष्ठानम परमत प्रतिष्ठित सकंद सकंदरो दुर्यो वड्डो वायु वाहन वासुदेव वृद्धभानुरादिदेव पुरंदर अशोक सतारण तार सूर सौरी जनेश्वर अनुकूल स्थावृत्त पदम पदम निवेशन प्रदम नाभो रविंदास प्रदम गर्भ शरीर भट्ट महर्षि रुद्रोवतात्मा मासो गर्दव अतुला सर्वो भीम संयोगो हवीर हरि सर्वलक्षण लक्षण नो लक्ष्मी वंशमिति जय विश्व रोहितो मार्गो हेतु दामोदर सह महिद्रो महाभागो वेगवान मितासन उद्भव शोभनो देव श्री गर्भ परमेश्वर करणम कारणम कर्ता विकर्ता गहनो गुह व्यवसाय व्यवस्थान संस्थान स्थानंदो ध्रुव प्रसिद्ध परम स्पष्ट तुष्ट पुष्ट वेसन रामो विरामो विरजो मार्गो नयो नयन वीर शक्तिम तम चेष्टो धर्मो धर्म विदुत्तम वैकुंठ पुरुष प्राण प्राण दैपर न पृथु हिरण गर्भो शत्रुघ्नो व्याप्तो वायुर्धोष जय ऋतु सुदर्शन काला परमेष्टि परिग्रह उग्र समोत्सरो दक्षो विश्रामो विश्व दक्षिण विस्तार स्थावर स्नानुर प्रमाण बीज मव्यम अठो नठो महाकोशो महाभोगो महाधन अनिर्विष्णु सतविष्टो भूधर्मयुपो महामख नस्तर ने नस्तरी शम शाम शमीहन यज्ञ जो महजश्चय कर्तुम शास्त्र शताम गति सर्वदर्शी मुक्तात्मा सर्गो ज्ञान मुक्ततम सुवृत्त सुमुख सूक्ष्म सुघोष सुगत सुवत मनोहरो दित करो दो वीर बाहुर विदारण स्वापन्न सोयापि नेकात्मा ने कर्म करते उत्सरो सलोवसी रतन गर्भो धनेश्वर धर्मकुप धर्मकट धर्मी सत सत अक्षर अक्षरम अभिज्ञाता शास्त्रम सुरविधाता कट लक्षण गवस्तिन्य में सप्त सीओ भूत महेश्वरम आदिदेव महादेव देवेश्वर देव भरत गुरु उत्तरो गुप्तिर्गुप्ता ज्ञान गम्य पुरातन शरीर भूत भरत भोक्ता कपिंद्रो भूरि दक्षिण सोम पो अमृत तपै सोम पुरजित पुरुषोत्तम विनियोजय सत्य संदो दासार सातवताम पति जियो विनय जियाता साक्षी मुकुंदो मित विक्रम अनभो निद्रतात्मा महोतधिशयो अनंत कै अजो मार है स्वाभायो जिता मित्र प्रमोदन आनंदो नंदनो नंद सत्य धर्मा त्रिविक्रम महर्षि कपिलाचार्य कर्तव्यो मेदनीपति त्रिबदस त्रिदशादक्षो महाश्रृंग महावराहो सौ गोविंद सुसेन कांगति गुह्यो गंभीरो गहनो गुप्त चक्कर गदाधर वेदा स्वांगो जित कर्षणो दृढ़ संकर्षणो अच्युत वर्णो वर्णो वर्ष पुष्करासो महामना भगवान भगवान नंदी वनमाली हलायुध आदित्यो ज्योतिरादित्य सहस विष्णु गति सतम सुधन्वाखंड परशुर दारुणो दर्विन पद दिविस परग सरग दर्गवासो वासिस्पतिर्योनिज तिसामा सामग सामा निर्वाण भेजनम भिषक संन्यास कर क्षम शांतो निष्ठा शांति प्रायणम शुभांग शांति दष्टा कुमुद कवलेशया गोवितो गुप्तिर्गुप्ता वर्ष वास वर्ष प्रिय अनिवर्ती नियुक्तात्मा शमशेमता शेम शिव श्री उत्सा श्रीवास श्रीपति श्री मतामवर श्री श्री श्रीनिवास श्रीनिधि श्री भावन। श्रीधरा श्रीकरा श्री या श्रीमालोकतरेशः त्रैक्ष स्वक्ष स्वंग सतानंदो नंदिर्ज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्ति संशय उदीर्ण स्रोतस्सुर्निशाश्वत सित्र भूषयो भूषणो भूतिर्विशोक शोकनाशन अर्जित मानर्जित कुंभ्यो विशुद्धात्मा विशोधन अनिरुद्धरो पट्टिरथ प्रदमनो विक्रम काल नेमि निहावीर काल नेमि निहावीर सौरी सुरजनेश्वर त्रिलोकात्मा त्रिलोकेश केशवा केशी हा हरि कामदेव कामपाल कामिकांत कृतागम अनिर्देश पूर्व विष्णुर्वीरो धनंजय ब्रह्मान्यो ब्रह्मा कंठ ब्रह्मा ब्रह्म ब्रह्म विदन ब्रह्मा विद ब्रह्माणो ब्रह्माई ब्रह्मा गो ब्रह्मांड प्रिया महाकर्मो महाकर्मा महातेजो महारगह महाकर्तुर महायजुआ महायज्ञो महावि सत्य सत्य प्रिय स्तोत्र सतुति स्तोत्र रणप्रिय पूरणपुर जिता पुण्य पुण्य कीर्ति नाम मनोज वस तीर्थ करो वसु रेता वसु पड्डा वसु पड्डो वासुदेवो वसुर वसु मनाहावी सद्गति सत्कर्ति सत्ता सतभूति सत्परायण सूरसेनु द्विचेष्ट सन्निवास स्वयामनु भूता वासु वासुदेव सुरासनी नलो नल दर्पा दर्पदो दर्पो दर्धरो अथा पराजित विषमूर्तिर दीप्तमूर्तिर्मूर्तिमान अनेक मूर्तिर अव्यक्त सतमूर्ति सतानन एकोनेक स्व कमय किम यत पदम नूततम लोकबंधुर लोकनाथो माधव भक्तवत्सल सुवर्णवर्णो हिमांगो वरांगश्चंदनागदी वीरा विषम सुन्नो दत्ताशी चलस्थल अमानी मान्यो मान अमानी मांदो मान्यो लोक स्वामी त्रिलोक द्रक सुमेधा मेध जो धन सत्य मेधा धराधर तेजो वर्षो दुटिधर सर्वशास्त्र भट्टामर पिरग्रो निग्रो विग्रो नेक श्रृंगो गदा गर्ज चतुर्मूर्तिश्चतुर्बाहुश्चतुर्गति चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात समावृत्तो नियुक्तात्मा दुर्जो दुट्टी कर्म दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोक सारंग सुतन सुतंतु वृद्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागम उद्भ सुंदर सुंदो रतनाभ सुलोचन अर्को वासन सरंगी जयंता सर्विजयी सुवर्णबिंदुर शोभ सर्गामणी स्वेश्वर महाहृदो महागृदो महाभूतो महानिधि कुमुद कुंदर कुंद पर्जन्य पावनो नल अमृतासु अमृतफु सर्वज्ञ सर्वतोमुख सुलभ सुबर सिद्ध शत्रु जित शत्रुतापन नेत्रोदो दुम्बरो अश्वत्थानुर्धनिसूदन शस्त्राची सपजीव सदा सपत्वान अमूर्ति नगो चिंत्यो भयकृद भयनाशन अनुर्भरकस्थूलो गुण भरण निर्गुणो महान द्रस्व द्रस्वास प्रांग वंश वर्धन पार भटकटितो योगी योगी ससर कामदा आश्रम समसाम सुपर्ण वायु वाहन धनुर्धरो धनुर्वेदो दंडो दम युतादम अपराजित सर्वस्व नियंता नियमो यम सत्यवान सात्विक सत्य सत्य धर्म परायण अभिप्राय प्रिय हो हर प्रिय कट प्रीति वर्धन विहार संगतिर्ज्योतिर सुरुचिर्हुत भोग विभू रविर्विरोचन सूर्य सविता रविलोचन अनंतो हुत भुग भोक्ता सुखदो नेक जो गर्ज अनिर्विष्णु सदामर्षि लोकाधिष्ठान मद्भुत सनातन सनातनम कपिला कपिल पव्य सवस्ति सवस्ति करत सवस्ति सवस्ति भुग सवस्ति दक्षिण राधर कुंडली चक्री विक्रमोजित शासन शब्दाधिक शब्द शशिर शरीर कर अंकुर पेशलो दक्षो दक्षिण समी नाम वर विद्वतमो वित्त भय पुनर्सबन कीर्तिन उतारनो दुष्कटिहा पुण्य दुख सुपन्नासन वीरारक्षण संतो जीवन परवशिता अनंत रूपो अनंत श्री जित मनुर्भयाप है चतुर्थो गभीरात्मा विदिशो व्याधिशो दिशा अनादिर्भूर्भवो लक्ष्मी सुवीरो रुचिरांगद जननो जन्म जन्माधिर भीमो भीम पराक्रम आधार नीलियो दाता पुष्पहास प्रजाग्र उड्डग सत्पथाचार प्राण ड प्रण प्रण परमाणम प्राण नीलिया प्राण भट प्राण जीवन। ततव ततक विदेकात्मा जन्म मृत्यु जरा दिग भूर्भव सवस्त्रुतार सविता पर पितामह यज्ञो यज्ञपतिरिजवा यगांगो यज्ञवाहन यज्ञ यज्ञ साधन यगांत कृतगुह्य मन मन्नाद एव च आत्म योनि स्वयं जातो व्याख्यान श्रम गायन देवकी नंदना दृष्टा क्षितिज पापनाशन संभरनंद की चकरी सारंग धनवा गदाधर रथांग पानि शोभ सिर पहरनायुध रथांग पानि शोभ सिर पहरनायुध सिर पहरनायुध ओम नमः इति कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्र दिव्यानां शेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमित्रेण च मानुवा वेदांत गोब्रह्मण शय्या क्षेत्रीय विजयी भवेत् विषयोधन समृद्ध शास्त्रदर्शकमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामनाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्ति मानस सदोस्थाय शुचि दत्त मानसा सहस्त्रं वासुदेवस्य नाम नामेत प्रकृत्येत् यश प्राप्नोति विपुलं ज्ञाति प्रधानमेव च अचलं श्रेयमाप्नोति श्रेयः प्राप्तुं नुत्ततम् न भवं कवचिदाप्नुवन्ति वीर्यं तेजस्य विन्दति भवता रोगो दुतिमान् बलरूप गुणान्विता रोगार्तो मुच्यते रोगात् बुद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन आपदा दुर्गा न तीर्थयासु पुरुषा पुरुषोत्तम सत्वन्नाम सहस्त्रेण नित्यं भक्ति समन्विता वासुदेवा सर्वमित्रो वासुदेव प्रायण सर्वपाप शुद्धात्मा याति ब्रह्मा सनातनम न वासुदेव भक्तानां शुभम विद्यते कवचित जन्म मृत्यु जरा व्याधि भयं नोपजायते इमं सत्वमधीयान श्रद्धा भक्ति समन्विता युद्धतातं सुख शांति श्री धरती समट्टि कीर्ति न क्रोधो न च मात्सर्यं न लोभो न शुभामति भवन्ति कण्ठपुण्णानां भक्तानां पुरुषोत्तमे यदो सच्चन्द्रायणक्षरा खं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विदत्तानि महात्म ससुरासुरगन्धर्व ससरोगराक्षसं जगत्वसे वट्टेदं कृष्णं सचराचरम् इंद्रियाणि मनोबुद्धिं सत्यं तेजो बलं दत्ति वासुदेवात्म कान्याहं क्षेत्रं क्षेत्रं एव च सर्वागमनाचार प्रथम परिकल्पते आचार प्रभु धर्मो धर्मस्य प्रभुरक्षित ऋषिर पितरो देवा मा भूतानि दातव जगमा जगमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साम्यकं विद्याशिल्पादिकरं च वेदाशास्त्राणि वेज्ञानमेतत् सर्वं जनार्दन्यात् एको विष्णुर्महद्भूतं पृथग्भूतान्येक स त्रिलोकान् वाप्य भूतात्मा गुटकट्टे विश्वभोगविव इमं सत्वं भगवतो विष्णुर्वासिं कीर्तितं पठेद् इच्छेत् पुरुषा सया प्राप्तुं सुखानि च विश्वेश्वरं मजं देवं जगता प्रभुवाप्यं भजन्ति ये पुष्करासं न ते यान्ति प्राभवं भजन्ति ये पुष्करासं न ते यान्ति प्राभवम्। ओम तदस्ति श्री महाभारते षट्शास्त्र्यां संहितायां वैयासिक्यामानुशासनिके प्रवणि विषम युधिष्ठिर संवादे श्री विष्णु दिव्य सहस्त्र नाम स्तोत्रम्। हरि ओम तत्सत् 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 हरि ओम नमः शिवाय। अथ दानम्। शान्तकारं भुजगसेनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघावरणं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविर्धानगम्यं वन्दे विष्णुं भवहरं सर्वलोकैकनाथं वन्दे विष्णुं भवहरं सर्वलोकैकनाथं। हरि ओम नमः शिवाय।